श्री स्वामी समर्थ. श्री सूक्त. हरि ओम. हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चंद्राहिरण्यमे लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मी मन्पगामिनीं अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीं श्रियं देवीमुपहवये श्रियमां देवी जुषताम् कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसादिजातो वनस्पतिरुक्षत्वबिलः तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसकाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूतिसमृद्धश्च सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाचः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि संभवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्त्रजन्तु सिग्धानि चिक्लित वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिरणी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्यमे लक्ष्मी जातवेदो माव ताम् आवह जातवेदो लक्ष्मी मन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत. श्री स्वामी समर्थ. श्री कुलदेवता चरणार्पणमस्तु. हरि ओम. हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्राहिरण्यमे लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मी मन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम्
अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीं श्रियं देवीमुपहवये श्रियमां देवी जुषताम् कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसादिजातो वनस्पतिवृक्षत्वबिलः तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूतिसमृद्धश्च सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाचः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि वस मे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिर्णी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओं हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्राहिरण्मये लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीं श्रियं देवीमुपहवये श्रियमां देवी जुषताम् कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम्
चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसादिजातो वनस्पतिवृक्षत्वबिलः तस्य फलानि तपसा मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशम्याम् अभूतिसमृद्धे च सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाच्यः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि चिक्लितवसे मे वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिर्णी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओम। हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीम् श्रियं देवीमुपहवये श्रियमां देवी जुषताम् कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसादिजातो वनस्पतिवृक्षत्वबिलः तस्य फलानि
तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपैन्तु मा देवसकाः कीर्तिश्च मनीनास प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशम्याम् अभूतिसमृद्धश्च सर्व निर्दुमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाच्यः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाः स्रजन्तु सिग्धानि चिक्लितवसे मे वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिर्णी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजन्म सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओम। हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीं श्रियं देवीमुपहवये श्रियमां देवी जुषतां कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसादिजातो वनस्पतिवृक्षत्वबिलः तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपैन्तु मा देवसकाः कीर्तिश्च मनीनास प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशम्याम्
अभूती समृद्धच सर्व निर्दुमे गृहात गंधद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाच्यः सत्यमसि महिं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि संभवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि चिक्लित वसे मे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिरणी पुष्टि पिंडला पद्मालिनी चंद्रा हिरण्मय लक्ष्मी जातवेदो माव ताम आवह जातवेदो लक्ष्मी मनपगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पंचदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओम। हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चंद्रा हिरण्मये लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मी मनपगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीम् श्रियं देवीमुपहवये श्रियमां देवी जुषताम् कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चंद्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्ण तपसादिजातो वनस्पतिरुक्षत्वबिलः तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूति समृद्धच सर्व निर्दुमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाच्यः सत्यमसि महिं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः
कर्दमने प्रजाभूता मयि संभवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि चिक्लित वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिरणी पुष्टि पिंडला पद्मालिनी चंद्रा हिरण्मये लक्ष्मी जातवेदो माव ताम आवह जातवेदो लक्ष्मी मनपगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओम। हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चंद्रा हिरण्मये लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मी मनपगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीम् श्रियं देवीमुपहवये श्रियमां देवी जुषताम् कां सोस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चंद्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्ण तपसादिजातो वनस्पतिरुक्षत्वबिलः तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूति समृद्धश्च सर्व निर्दुमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाचः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि संभवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि चिक्लित वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले
आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिरणी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजन्म सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओम। हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीं श्रियं देवीमुपहवये श्रियमां देवी जुषतां कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसादिजातो वनस्पतिरुक्षत्वबिलः तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूतिसमृद्धे च सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाच्यः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि चिक्लितवसे मे वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिरणी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव
ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओम। हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्राहिरण्यमे लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम्। अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीम् श्रियं देवीमुपहवये श्रियमां देवी जुषताम्। कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम्। चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी। नाशतां त्वां वर्णे आदित्यवर्णो तपसादिजातो वनस्पतिरुक्षत्वबिलः तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा। देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे। क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूतिसमृद्धे च सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम्। मनसा कामाकुचितं वाच्यः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः। कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम्। अपाहास्रजन्तु सिग्धानि चिक्लितवसे वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले। आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव। आद्रा पुष्यकिरणी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्यमे लक्ष्मी जातवेदो माव। ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत।
श्री स्वामी समर्थ. श्री कुलदेवता चरणार्पणमस्तु. हरि ओम. हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्राहिरण्यमे लक्ष्मी जातवेदो माव तां माव जातवेदो लक्ष्मीमन्पगामिनीं अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीं श्रियं देवीमुपहवये श्रियमां देवी जुषतां कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसादिजातो वनस्पतिरुक्षत्वबिलः तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूतिसमृद्धश्च सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाच्यः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि वस मे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदा माव आद्रा पुष्यकिरणी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्यमे लक्ष्मी जातवेदो माव तां आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत. श्री स्वामी समर्थ. श्री कुलदेवता चरणार्पणमस्तु.
हरि ओम हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्राहिरण्यमे लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीम् श्रियं देवीमुपहवये श्रियमां देवी जुषताम् कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसादिजातो वनस्पतिरुक्षत्वबिलः तस्य फलानि तपसा दन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूतिसमृद्धश्च सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाचः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि चिक्लितवसे मे वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिरणी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्यमे लक्ष्मी जातवेदो माव ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओम हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्राहिरण्यमे लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीम्
श्रियं देवीमुपहवये श्रियमां देवी जुषताम् कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्ण तपसादिजातो वनस्पतिवृक्षत्वबिलः तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूतिसमृद्धे च सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाच्यः सत्यमसि महिं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि चिक्लितवसे वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिर्णी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओं हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्राहिरण्मये लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीम् श्रियं देवीमुपहवये श्रियमां देवी जुषताम् कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां
चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसदिजातो वनस्पतिवृक्षत्वबिलः तस्य फलानि तपसा दन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसखाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशम्याम् अभूतिसमृद्धे च सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाच्यः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि चिक्लितवसे वसमे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिर्णी पुष्टिपिण्डला पद्मालिनी चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजन्म सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओम। हिरण्यवर्णां हिरण्यं सुवर्णरजतस्रां चन्द्रा हिरण्मये लक्ष्मी जातवेदो माव तामाव जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं वन्दे गामश्वं पुरुषाम् अश्वपूर्वारतमध्या हस्तनादप्रबोधिनीम् श्रियं देवीमुपहवये श्रियमां देवी जुषतां कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्यसितां पद्यवर्णां तामिहोपहवये श्रियम् चन्द्रां प्रभसां यशसा ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरण्यं प्रपद्ये लक्ष्मी नाशतां त्वां वर्णे आदित्यवर्णो तपसदिजातो वनस्पतिवृक्षत्वबिलः
तस्य फलानि तपसादन्तु मायान्तराक्षा बाह्या लक्ष्मीः उपेन्तु मा देवसकाः कीर्तिश्च मनीना स प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदीं ददातु मे क्षितिपाशामलां ज्येष्ठाम् अलक्ष्मीनाशाम्याम् अभूतिसमृद्धश्च सर्व निर्दुमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्रियम् मनसा कामाकुचितं वाचः सत्यमसि महीं पशूनां रूपमन्यस्य मयि श्रियः श्रियतां यशः कर्दमने प्रजाभूता मयि सम्भवं कर्दनं श्रियं वासे मे कुले मातरं पद्मालिनीम् अपाहास्रजन्तु सिग्धानि चिक्लित वस मे गृहे नीचदेवी मातरं श्रियं वासे मे कुले आद्रायः किरीन्यष्टि सुवर्णां हेमालिनी सूर्यां हिरण्यमयी लक्ष्मी जातवेदामाव आद्रा पुष्यकिरणी पुष्टि पिंडला पद्मालिनी चंद्रा हिरण्मय लक्ष्मी जातवेदो माव ताम् आवह जातवेदो लक्ष्मीमन्पगामिनीम् अस्यं हिरण्यं प्रभुत्वो गावो दाश्वान् वन्दें पुरुषाहम् यः शुचिः प्रयतो भूत्वा जुहुयादाजमन्व सूक्तं पञ्चदर्चं च श्रीकामः सततं जपेत। श्री स्वामी समर्थ। श्री कुलदेवता चरणार्पणमस्तु। हरि ओम। हिरण्यवर्णा हिरण्ये सुवतरजतां चंद्रा हिरण्मये लक्ष्मी जातवेदामाव तामाव जातवेदा लक्ष्मी मनपगामिनीं यस्यं हिरण्ये वन्दे गामश्वपुरुषाम् अश्वपुरारतमध्य हस्तिनादप्रवदिनीं श्रियं देवीमुपहवे श्रियमां देवी जुषतां कां सोऽस्मिता हरिण्यप्रकाराद्रां ज्वलन्तीं तृप्तां तर्पयति पद्यसितां पद्यवर्णातामिहोपहवे श्री चन्द्रप्रभसायश ज्वलति श्रियलोके देवजुष्टामुदारां तां पद्मिनी शरण्यं प्रपद्ये लक्ष्मीनाशतां वर्णे आदित्यवर्णा तपसति जातो वनस्पतिवृक्षत्वबिलः तस्य फलानि तपसान्तो मायान्तराक्षा बाह्या लक्ष्मी उपेन्तु मा देवसखा कीर्तिश्च मनीना स प्रादुर्भोऽस्मि राष्ट्रेणास्मि कीर्तिमुदीदतु मे क्षितिपाशामलां ज्येष्ठा लक्ष्मीनाशमभूतिसमृ सर्वनिर्धूमे गृहात् गन्धद्वारा दुराधरा नित्यपुष्टा किरीशिनी ईश्वरी सर्वभूतानां तामिहोपहवे श्री मनसा कामाकुचवाचा सत्यमसि मयि पशूनां रूपमय्यस्य मयि श्रिया श्रियता यशः कर्दमने प्रजाभूता मयि सम्भव कर्दनं श्रियवासे मे कुले मातरं पद्मालिनीम् अपाश्रीजुन्तो च सिग्धानि चिक्लिवसे मे गृहे च देवी मातरं श्रियवासे कुले मे कुले आद्रा या किरण्यष्टि सुवर्ण हेमालिनी सूर्या हिरण्मय लक्ष्मी जातवेदामाव आद्रा पुष्करिणी पुष्टि पिंडला पद्मालिनी चंद्रा हिरण्मय लक्ष्मी जातवेदामाव तामाव जातवेदा लक्ष्मणपगामिनी मत्स्यं हिरण्य प्रभुतो गावो दाश्वा वन्दे पुरुषां यः शुचिप्रयतो भूत्वा जुहुयादाजं सूक्तं पञ्चदर्चं च श्रीकाम सतत जपेत। फलश्रुति पद्यानां पद्यौरु पद्याक्षि पद्य संभवे तन्मे भजसि पद्याक्षेण सौख्यमालाभ्याम् अश्वदाय गोदाय धनदाय महाधने धनं मे लभता देवी सर्वकामच्च देहि मे
पद्यानां पद्ये विपद्य पत्रे पद्य प्रिये पद्य दलायताशी विश्वप्रिय विष्णु अनुकलेत पादपद्यमयी संधी सत्वं पुत्रपौत्र धनं धान्यवास्त्रशवति गविमृतं प्रजनां भवसि माता आयुषुतं करोतु मे धनमाग्ने धनमायुं धनसूर्य धनवसु धनमिन्द्र बृहस्पतिवर्णं धनमास्तु मे वैनते सोमं पेयुतवत्रा सोमं धनिस्य सोमिनामयं दयातु सोमिनाः न क्रोधो न चमत्सर न लाभो न शुभमति भवति कृतपन्यानां भक्तं श्रीसूक्त जपेत सरसी जनालय सरजस्ते धवलतारकुशगंधमल्य शोभे भगवती हरिवल्लभे मनोज्ञ त्रिभुवनभूती करी प्रसाद मया विष्णुपत्नी क्षमादेवी माधवी माधव प्रिय लक्ष्मीप्रिय सखी देवी नामच्युतवल्लभा महालक्ष्मीच विद्महे विष्णुपत्नीच धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वायुष्यारोग्यमाविधात शोभमान मह्यते धनं धान्यं धनं पशुबहुपुत्रलाभं शतसत्तरं दीर्घायुते श्रीसूक्तम् श्री कुलदेवता चरणार्पणमस्तु।